संभाषण वर्गस्य दशमदिनाङ्के स्व अनुभूतिं वक्तुम् अत्र उपस्थितः अस्मि। प्रथमतः पूर्वे अहं संस्कृतभाषया सम्यक् रूपेण न वदामि स्म, परन्तु संस्कृतसम्भाषणस्य शिक्षणेन अधुना किञ्चित् वक्तुं समर्थः इति अनुभवामि। द्वितीयतः यदि वयं सर्वे संस्कृतं वदिष्यामः, संस्कृतेन सम्भाषणं कुर्मः, तर्हि 26 दैवीगुणम् अस्माकं समीपे आगतवन्तः इति मम चिन्तनीयः। तर्हि एकः प्रश्नः भविष्यति, 26 दैवीगुणानि कानि च तानि? कोऽपि वदति वा? बालिकासु, बालकेषु? अस्तु, अहं वदामि। श्रीमद्भगवद्गीतायां 16 अध्याये देवासुर संपद्विभागयोगे परमात्मा श्रीकृष्णः वदति, अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् त्यागः शान्तिरपैशुनम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम्। यः संस्कृतं वदति तस्य समीपे 26 दैवगुणानि स्वयम् आगच्छन्ति। तृतीयतः सम्भाषणवर्गतः अहं प्रतिदिनं नूतनं ज्ञानं लब्धवान्। पुनश्च मार्गदर्शकानाम् उद्बोधनं मम जीवने बहु परिवर्तनम् आनयति। अतः कश्चन वदति, अमृतं संस्कृतं मित्रं सरसं सरलं वचः भाषासु महनीयं यद् ज्ञानविज्ञानपोषकम्। शेषतः नीतिकार चाणक्यः वदति, यदि वयं सर्वे संस्कृतं वक्तुम् असमर्थः, तर्हि श्लोकेन वा तदर्थेन पादेनैकाक्षरेण वा अवन्ध्यं दिवसं कुर्यात् दानाध्ययनकर्मभिः। द्वितीय अध्यायस्य 13 श्लोकः इदम्। चाणक्यः वदति, केवलं संस्कृतश्लोकः एव पठन्तु, क्रमशः संस्कृतमुखे आगमिष्यति इति उक्त्वा विरमामि। विस्तरात् जय भारत।